इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तल्जनचत्ते स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वा। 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 सकल भुवननाथम तब जिनेन्द्रम सुरेन्द्रै रविष्टमाप्तम स्नातकम स्नाप्य यद्विष्णुवारामिन्द्र प्रभातु भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वा। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वा। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वाहा। जल्दी खाली करो, दूसरा उठाओ। ओम ह्रीं अरम सुगंधित बपू विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम श्वेत रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम मलमूत्र रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम हितमित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम अतुलबल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम श्वेत रक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम सम चतुः विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम वज्रविषम नारद सहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम सुविक्षता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम आकाशगमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम कबलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम नक्केश वृद्धि रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम अपलक दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम छाया रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम सर्वभाषा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम मैत्री भाव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम दिशा निर्मलता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम निर्मल आकाश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम सर्व ऋतु फलित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम निर्मल भूमि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम स्वर्ण कमल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम सुगंधित पवन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम जयध्वनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम गंधोदक वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम कंटक भूरहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम पंच आश्चर्य विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम अशोक वृक्ष विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम छत्रत्रय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय शरणे नमः। शुभान्ते स्वाहा। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे शुभान्ते स्वाहा। ओम ह्रीं अरम दुंदुभि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शरणे। सुमन्ति स्वाहा। ॐ ह्रीं अरं दिव्य ध्वनि विशेषण श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अनंत ज्ञान विशेषण श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अनंत दर्शन विशेषण युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अनंत सुख विशेषण युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अनंत बल विशेषण युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। ह्रीं अरं मन ज्ञान बुद्धि ऋद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं केवल ज्ञान बुद्धि ऋद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं बीज बुद्धि ऋद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं कोष्ठ बुद्धि ऋद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं पदानुषाणि बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं सभिन्न श्रोतत्व बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दूर स्वादित्य बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दूर ह्रीं अरं दूर घ्राणत्व बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दूरदर्शित्व बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दूर श्रवणत्व बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दश पूर्वित्त बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं चतुर्दश पूर्वित्त बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं प्रज्ञा श्रवण बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं प्रत्येक बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं वादित्य बुद्धिरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अणिमा विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं महिमा विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं लघुमा विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं गरिमा विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं प्राप्ति विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं पराक्रम विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं ईशत्व विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं भाष्यत्व विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अप्रतिघात विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अंतर्ध्यान विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं कामरूप विक्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं नवस्थलगामिचानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं जलचारण क्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं जंघाचारण क्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं तन्तुचारण श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं ज्योतिषाणिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं मरुच्चारण क्रियानिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं उग्रतपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दीप्त तपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं तप्त तपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं महातपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं घोर तपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं घोर पराक्रम तपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अघोर ब्रह्मचर्य तपरिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं मनवचन काय त्रियोग श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं आमर्ष औषसिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं छैल औषसिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं जल औषसिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं मल्ल औषसिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं विप्रस औषसिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं सर्व औषसिद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं मुख निर्विसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दृष्टि निर्विसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं आसीविसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं दृष्टि विसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं क्षीर स्राविरसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं मधुस्राविरसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं अरं अम्रस्राविरसृद्युक्त श्री मनुष्योत्नाथ जनेन्द्राय नमः। सुमन्ति स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जय जय दय दय पच पच पाचे पाचे। ॐ नमो अरहं झं झीं छीं हं सं झं वं ह्रा या शा छां छीं छूं छे छै छौं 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 छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमोरति भगवते श्रीमते ठाडस्माकं भारतवर्ष में जितने आचार्य मुनि आर्यका छुल्लक छुलिका संघ है, समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वगुणार्थम श्रीमद् भगवत अर्हक सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान अखिलेश जी, श्रीमती मंजू जी, अर्पित जी, श्रीमती नेहा जी, आकर्ष जी, रुचिका जी, राहुल जी, महेश चंद जी, श्रीमती प्रमिला जी, अंकुर जी, सुचिता जी, आदिश जी, समस्त हैदराबाद चिलीगुड़ी परिवार के लिए बहुत बहुत शुभकामना। परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। ज्ञानचंद जी जैन, मंजू जैन, आशा जी, नरेश जी, महिमा जी, ऐरा जी जैन, जिनाय जैन, सांगानेर जयपुर निवासना पूरे परिवार के लिए बहुत बहुत सारी शुभकामनाएं। श्रेष्ठी राधेश्याम जी, सुनील जी, कविता जी, अनिल जी, ममता जी, अमित जी, ज्योति जी, कनिष जी, फागुनी जी, जयपुर परिवार के लिए शुभकामनाएं। श्रेष्ठी कंवरपाल जी, श्रीमती सरिता जी, मोहित जी, डॉली जी, पारस जी, पर्व जी, अरहम जी, मनीषा जी, नथुलाल जी, समस्त वाणी जी, नमो जी, देहरादून परिवार के लिए बहुत बहुत शुभकामना। श्रेष्ठ नरुका जी, तेजमल जी, प्रेमदेव जी, प्रकाशन चंद्र जी, कन्हैयालाल जी, अंजना जी, पारस देवी जी, सतीश जी, इंदिरा जी, कमल जी, प्रेमदेव जी, संजय जी, मनोज जी, मनीष जी, आशीष जी, अक्षत जी, आर्यन जी, अयान जी, इका जी, अमन जी, निबी जी, समस्त परिवार अजमेर धोनी निवासना पूरे परिवार के लिए बहुत बहुत शुभकामना। श्रेष्ठ श्रीमती अर्चना जी, राजीव जी, श्रीमती नीलम जी, मोक्ष जी, अक्षिता जी, तरुण जी, नंदिनी जी, अनुज जी, आरव जी, अभि जी, समस्त परिवार इंदौर के लिए शुभकामना। आदर्श नर्सिंग महाविद्यालय अनंतपुरी बागेदौरा के लिए स्थायी मान्यता हेतु बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठी गजेंद्र जी, श्रीमती माया देवी जी, गौतम जी, गिरीश जी, गौरव जी, गिन्नी ग्रुप परिवार इंदौर के लिए बहुत बहुत परिवार सुख शांति समृद्धि आरोग्यता की मंगल गजेंद्र जी के लिए मंगलमय शुभकामना। सपना जी पुत्र कृष्ण पुत्री कृष्ण कुमार जैन समस्त परिवार अलवन निवासना। श्रेष्ठी भारत भूषण जी, रूपा जी, समस्त परिवार अंबाला हरियाणा कैंट निवास। श्रेष्ठी केवल चंद जी, चंदा देवी जी, अमित जी, कोमल जी, मानव जी, डीमापुर नागालैंड निवासना। मीनू जैन, सुरम्य चंद जैन समस्त परिवार ट्रांसपोर्ट नगर आगरा निवास। हार्दिक जैन के जन्मदिन की बहुत बहुत मंगलमय शुभकामना। किरण जैन काला, विनय जी, अजय जी काला परिवार समाज मणिपुर इम्फाल निवासना। उपस्थित समस्त राज समस्त तीर्थरक्षक गोरक्षक विधानकर्ता परिवार के मंगल शुभकामना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परस्वर्ग प्रजंतुनः। ओम विश्वाद श्री वर्धमान पर्यंता चतुर्विंशति अरंतु भगवंता सर्वज्ञ परमंगल नाम दिया समस्त शांतिहर परिवार मित्र सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र सिद्धिं प्रच्छन्तु नः। ओम नमरते भगवते श्रीमते श्रीमत् पास्थितंकराय श्रीमद् रत्न कृपाय दिव्य तेजमूर्तय प्रभा मंडल मंडिताय द्वादश गण सहिताय अनंत चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टदोषरिताय षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्माने परम सुखाय त्रिलोकमय व्याप्त अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मण बृहत्फला मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठी अखिलेश जी, श्रीमती मंजू जी, श्री अर्पित जी, श्रीमती नेहा जी, आकर्ष जी, रुचिका जी, राहुल जी, महेश चंद जी, श्रीमती प्रमला जी, अंकुर जी, सुचेती जी, आदिश जी, चिलीगुड़ी परिवार हैदराबाद परिवार के लिए बहुत बहुत मंगल शुभकामना। श्रेष्ठी ज्ञानचंद जी, मंजू जी, आशा जी, नरेश जी, महिमा जी, एरा जी, जिनाया जी, सांगानेर जयपुर परिवार के लिए बहुत बहुत श्रीमान गजेंद्र जी, श्रीमती मायादेव जी, गौतम जी, गिरीश जी, गौरव जी, गिन्नी ग्रुप परिवार इंदौर के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी राधेश्याम जी, सुनील जी, कविता जी, अनिल जी, ममता जी, अमित जी, ज्योति जी, कनिष जी, फाल्गुनी जी, जयपुर परिवार शुभकामना। श्रेष्ठी कंवरपाल जी, श्रीमती सरिता जी, मोहित जी, डॉली जी, पारस जी, पर्व जी, अरहम जी, मनीषा जी, नथुलाल जी, वाणी जी, नमो जी, देहरादून परिवार के लिए बहुत बहुत शुभकामना। श्रेष्ठी नरुका देवी, तेजमल जी, प्रेम देवी जी, प्रकाश चंद जी, संतरा देवी, कन्हैयालाल जी, अंजना जी, पारस जी, सतीश जी, इंदिरा जी, कमल जी, प्रेम देवी, संजय जी, मनोज जी, मनीष जी, आशीष जी, अक्षय जी, आर्यन जी, अयान जी, काजी, अमाया जी, निबी जी, देहरादून अजमेर धूनी परिवार टोंक के लिए बहुत बहुत मंगल शुभकामना। श्रीमती अर्चना जी, राजीव जी, श्रीमती नीलम जी, मोक्ष जी, अक्षिता जी, तरुण जी, नंदिनी जी, अनुज जी, आरव जी, अभि जी, समस्त इंदौर परिवार की शुभकामना। आदर्श नर्सिंग महाविद्यालय आनंदपुरी भागीदौरा स्थायी मान्यता प्राप्त हो इसकी मंगलमय शुभकामना। श्रेष्ठ शाह सपना जैन पुत्री कृष्ण कुमार जैन अलवर निवासना। भारत भूषण जी, रूपा जी समस्त परिवार अम्बाला कैंट निवासना। श्रेष्ठ केवल चंद जी, चंदा देवी जी, अमित जी, कोमल जी, कमानव जी, समस्त परिवार डीमापुर नागालैंड निवासना। मीनू जैन, सुमीर चंद जैन समस्त परिवार ट्रांसपोर्ट नगर आगरा निवासना। हार्दिक जैन को जन्मदिन की बहुत बहुत शुभकामनाएं। किरण जी काला, विनय जी काला, अजय। जय जी काला समस्त परिवार मणिपुर इम्फाल निवासना समस्त की तीर्थ रक्षक गोरक्षक विधानकर्ता मंदिर निर्माणकर्ता दानदाता गौशाला निर्माणकर्ता परिवार के जिनका जन्मदिन उनके लिए शुभकामनाएं, जिनकी विवाह वर्षगांठ उनके शुभकामनाएं, किसी परिवार के रोगी या दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगलमय शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शानदार देखते हैं उन समस्त परिवार के लिए मंगलमय शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो श्री जिन विश्वमास्माकं सेवकानां सर्व दोष रोग सुख भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दोष कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथ शांति कराए दुखानि अशुभ कर्जन दुखानि अशुभ कर्जन दुखानि दुष्ट जन कतान मंत्र तंत्र दृष्टि मिष्टि छल क्षुद्र दोषान सर्व दुष्ट देव दाना वीर नहान संयोग दोषान राष्ट्रबली नागनित विज्ञानी स्थावर जंगम रसिक सर्पादिक दोषान सिंह दोषान परशक्तमाटन विद्वेशन मोहन वसीकरण दोषान ओम ह्री असभ्य श्री दिगंबर जन ज्ञानोदिति छित नारी प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्माण ज्ञान सन्नन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल स्वर भी शांति पूरा पूरा सर्जीवानंदनम सर्जनानंदनम सर्वभ्यानंदनम सर्वगोकुलानंदनम सर्वराजानंदनम रामनगर खेट करबट पट्टा पत्ता संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिश्लोकेषु व्याधि वृषम वर्जतम अभ्यंचरोगे शस्त्रस्तु विदयते। श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं श्रावक श्रेष्ठ श्रीमान अखिलेश जी श्रीमती मंजू जी अर्पित जी श्रीमती नेहा जी आकर्ष जी रुचिकर राहुल जी श्रेष्ठ श्रीमान महेश चंद जी श्रीमती प्रमला जी अंकुर जी श्रीमती सुचिता जी आदिश जी चिलीगुड़ी परिवार हैदराबाद परिवार के लिए बहुत बहुत मंगल। श्रेष्ठ गजेंद्र जी श्रीमती माया देवी जी गौतम जी गिरीश जी गौरव जी गिन्नी ग्रुप परिवार के लिए बहुत बहुत मंगल। श्री राधेश्याम जी सुनील जी कविता जी अनिल जी ममता जी अमित जी ज्योति जी गणेश जी फागुनी जी जयपुर निवासना पूरे परिवार के लिए मंगल। श्रेष्ठ कंवरपाल जी श्रीमती श्वेता जी मोहित जी डोली जी पाना जी पर्व जी अरहम जी मनीष जी नथुलाल जी वानी जी नमो जी देहरादून परिवार के लिए मंगलमय शुभकामना। समस्त तीर्थरक्षक गौरव प्रजान शवना तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु गोत्र धन सदा संतो सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्याण वृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासं सकल सुख फलिदल्पं धीरं वीरं सर्वचिकित कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रदिदुच्चै प्रतापं कांतिं शांति समाधि वृतता जित्मामुत्मां शांतिधारा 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 संपूजिकानां प्रतिपालकानां इतीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी अजमेर राजस्थान।